मंगलम भगवान विष्णु मंगलम मधुसूदन मंगलम देवकेशो मंगलम गरुड़ध्वज आधारार्थं श्रेष्ठानुस्वामिन्नामि प्रियताम् अततामिति गृह्णामि तदा लोकोऽपि वर्तते धन्यां श्रीपदे भुगन्यां लभनमर्जुनः अखिले गजोगजननीं भगेन पद्मावतीं चतुर्दश भवनाधीश्वराज श्रीमदे श्रीनिवास धर्मणि जया विश्वंभरं सर्वभूतः साक्षिण्यं सर्वदेवताः इमां लक्ष्मीं प्रदास्यामि सर्वेषां धारणाय च ओम कन्यादारयतु पुण्यं वर्धन्तां शिवाः वसन्तु सौमनस्य भक्तो अखिलत्रिरुद्धिं भवन्तो प्रबन्धो श्रीरत्रिति भवन्तो प्रबन्धो आत्रेयाद्रश्यामाणः प्रबलामिदागोत्रो फलस्य सुवीरभूपतेः